श्री हरये नमः श्री हरये नमः गोपिका जीवनस्मरणम् एकोनत्रिंशोऽध्यायः राजोवाच व्रतं पुंसवनं ब्रह्मन्ने भवता यजुदीरितं तस्य वेदितुमिच्छामि येन विष्णु प्रसीदति श्रीसुक उवाच शुक्ले मार्गशिरे पक्षे योषिद्भर्तुरनज्ञया आरभेत व्रतमिदं सार्वकामियमादितः निशम्य मरुतां जन्म ब्राह्मणान् अनुमन्द्रते स्नात्वा शुक्लवती शुक्ले वसितालङ्कृतान्तरे पूजयेत् प्रातराशात् प्राक् भगवन्तं शिजासके अलं ते निरपेक्षाय पूर्णकामनमोऽस्तु ते महाविभूतिपदये नमः सकलसिद्धये यथात्तं कृपया भूत्या तेजसा महिनोजसा दुष्टैश गुणैः सर्वैः ततोऽसि भगवान् प्रभुः विष्णुपत्नि महामाजे महापुरुषलक्षणे प्रियेथा मे महाभागे लोकमातर्नमोऽस्तुते ॐ नमो भगवते महापुरुषाय महानुभावाय महाविभूतिपदये सह महाविभूतिभिः बलिमुपकराणीति अनेनाकरकर्मन्त्रेण विष्णोः आवाहनार्घ्यपाद्योपस्पर्शनस्नानवास उपवीतविभूषण गन्धपुष्पधूपदीपोपकाराब्जुपचारांश्च समाहितः उपाहरेत् हविशेषं जुहुयादनले द्वादशाहुतिः ॐ नमो भगवते महापुरुषाय महाविभूतिपदये स्वाहेति श्रियं विष्णुं च वरदा वासिषां प्रभवादुभौ भक्त्या संपूजयेन् नित्यं यदीच्छेद सर्वसम्पदः प्रणमेत् दण्डवद्भूमो भक्तिप्रह्वेण चेदसा वशवारं जपेन्मन्त्रं ततः स्तोत्रम् उदीरयेत् युवां तु विश्वस्य विभु जगदः कारणं पदम् इयं हि प्रकृति सूक्ष्मा मायाशक्तिर्दुरत्यया तस्याधीश्वरः साक्षात् तमेव पुरुषत्परः तं सर्वयज्ञयुज्येयं क्रियेयं फलभुग्भवान् गुणव्यक्तिरियं देवी व्यञ्जको गुणभुग्भवान् तं हि सर्वशरीर्याप्ता श्री शरीरेन्द्रियाशया नामरूपे भगवती प्रत्ययं तम् अपाश्रयः यथा युवां त्रिलोकस्य वरदौ परमेष्ठिनौ तथा मदुत्तमश्लोक सन्तु सत्या सदाचिडः इत्यभिष्टूय वरदं श्रीनिवासं शिजासः तन्निस्सार्योपकरणं दत्त्वा च मनमर्चयेत् ततस्तु वीतस्तोत्रेण भक्तिप्रह्वेण चेदसा यज्ञोच्छिष्टमवघ्राय पुनरभ्यर्चयेद्धरिं पतिञ्च परजा भक्त्या महापुरुषचेतसा प्रियैस्तैस्तैरुपनमेतु प्रेमशीलस्वयं ततिः विभ्रियात् सर्वकर्माणि पत्न्या उच्चावचानि च कृतमेकतरेणापि दम्पत्योरुभयोरपि पत्न्यां कुर्यादनर्हायां पतिरेदत् समाहितः विष्णोर्व्रतमिदं विभ्रं न विहम्याते कथं जने विप्रां स्त्रिजो वीरवते स्रग्गन्धबलिमण्डनैः अर्चेदहरहर्भक्त्या देवं नियममास्थितः उद्वास्ये देवं स्वे धाम्ने तन्निवेदितमग्रदः आद्याद आत्मविशुद्ध्यर्थं सर्वकामर्थये यथा एतेन पूजाविधिना मासान् द्वादशकायनं नीत्वाथोपचरेत्साब्जी कार्तिके चरमेघनि स्वभूते उपस्पृश्ये कृष्णमभ्यर्च्य पूर्ववत् पयश्रितेन जुहुयात् चरुणा सह चर्पिषाम् भागयज्ञविधानेन द्वावसीवाहुतीपतिः आशिरःशिरसादाय द्विजैः प्रीतैः समीरिताः प्रणम्य शिरसा भक्त्या गुञ्जीत तदनुज्ञया आचार्यमग्रतः कृत्वा वाग्यतः सकन्धुभिः दद्यादु पत्नी चरोशेषं सुप्रजस्तं सुसौभगम् एतच्चरित्वा विधिवत् व्रतं विभोरभीप्सितार्थं लभते पुमानिः स्त्रीत्वे यदास्थादि लभेत सौभगं श्रियं प्रजां जीवपतिं यशो गृहं कन्या च विन्देत समग्रलक्षणं वनं च वीर हतगिद्विषागतिं मृतप्रजा जीवसुता धनेश्वरी सुदुर्भगा सुभगा रूपमग्र्यं विन्देद्विरूपा विरुजा विमुच्यते य आमजादीन्द्रियकल्पदेहम् एतत्पठन् अभ्युदये च कर्मणि अनन्ततृप्तिः पितृदेवतानाम् तुष्टाः प्रयच्छन्ति समस्तकामान् होमावसाने हुतभुक्षीर्हरिश्च राजन् महन् मरुतां जन्म पुण्यं दितेर्व्रतं चाभिहितं महत्ते श्रीहरये नमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दष्टस्कन्धे एकोनविंशोऽध्यायः श्रीहरये नमः।